जय गुरुजी। अथ श्री शिव महापुराणे सप्तम्या वायवीय संहिता उत्तर भाग अथ चतुर्दशोऽध्यायः। ईश्वर उवाच आज्ञाहीनं क्रियाहीनं श्रद्धाहीनं वरानने आज्ञार्थं दक्षिणाहीनं सदा जप्तं च निष्फलम् आज्ञासिद्धं क्रियासिद्धं श्रद्धासिद्धं ममात्मकम् एवं चेदक्षिणायुक्तं मंत्रसिद्धिर्महत्फलम् उपगम्य गुरुं विप्रम् आचार्यं तत्त्ववेदिनं जापिनं सद्गुणोपेतं ध्यानयोगपरायणं तोषयेतं प्रयत्नेन भावशुद्धिसमन्वित वाचा च मनसा चैव कायेन द्रविणेन च आचार्यं पूजयेद्विप्र सर्वदाति प्रयत्नतः हरुत्यश्वरथत्नानि क्षेत्राणि च गृहाणि च भूषणानि च वासांसि धान्यानि च धनानि च एतानि गुरवे दद्यात् भक्त्या च विभवे सति वित्तशायं न कुर्वीत यदिच्छेत्सिद्विमात्मनः पञ्चान्निवेद्य स्वात्मानं गुरवे सपरिच्छदम् एवं सम्पूज्य विधिवत् यथाशक्ति त्ववच्यतनम् आददीत गुरोत्मन्त्रं ध्यानं चैव क्रमेण तु एवं तुष्टो गुरुशिष्यं पूजकं वत्सरोषितं शुश्रूषुमनहङ्कारं स्नातं शुचिमुपोषितं स्नापयित्वा विशुद्धर्थ्यं पूर्णकुम्भधृतेन वै जलेन मन्त्रशुद्धेन पुण्यद्रव्ययुतेन च अलङ्कृत्य सुवेशं च गन्धस्रग्वस्त्रभूषणे पुण्याहं वाचरित्वा च ब्राह्मणान् विपूज्य च समुद्रतीरे नद्यां च गोष्ठे देवालयेऽपि वा शुचौ देशे गृहे वापि काले सिद्धिकरे तिथो नक्षत्रे शुभयोगे च सर्वदोषविवर्जिते अनुगृह्य ततो दद्यात् आज्ञां मम यथाविधि स्वरेणोच्चारयेत् सम्यक् एकान्ते ति प्रसन्नति उच्चार्योच्चारयित्वा तम् अवयोर्मन्त्रमुत्तमं शिवं चास्तु शुभं चास्तु शोभनोस्तु प्रियोस्त्विति एवं दद्याद् गुरुं मन्त्रमाज्ञां चैव ततः परम् एवं लब्ध्या गुरोन्मन्त्रम् आज्ञां चैव समाहित संकल्प्य च जपेन्नित्यं पुरस्मरणपूर्वकं यावज्जीवं जपेन्नित्यम् अष्टोत्तरसहस्रकम् अनन्यस्तत्परो भूत्वा स याति परमां गतिं जपेदक्षरलक्षणं चै चतुर्गुणितमादरात् नक्ताशी संयमी यस पौरश्वरनिकस्मृत य पुरश्चरणं कृत्वा नित्यजापि भूयेत् पुनः तस्य नास्ति समो लोके स सिद्धः सिद्विदो भवेत् स्नानं कृत्वा शुचो देशे बद्ध्वा रुचिरमासनं त्वया मां यदि सञ्चिन्त्य स्वगुरुं ततः उद्मुख प्रामुखो वा मौनी चेक्रागमानस विशोध्य पञ्चतत्त्वानि दहनप्लावनादिभिः मन्त्रन्यासादिकं कृत्वा सफलीकृतविग्रह आवयोर्विग्रहोऽध्यायन् प्राणापानौ नियम्य च विद्यात्स्थनं स्वकं रूपम् अशीं छन्दोद्धिदैवक्तं बीजं शक्तिं तथा वाक्यं स्मृत्या पञ्चाक्षरी जपेत् उत्तमं मानसं जाप्यं
उपाशुंश्चैव मध्यमम् अधमं वाचिकं प्राहुर् आगमार्थविशारदा उत्तमं रुद्रदैवत्यं मध्यं विष्णुदैवतम् अधमं ब्रह्मदैवत्यम् इत्याहुनमुहुनरनुर्पौर्वश यदुच्च नीचस्वरिते स्पष्टपदाक्षरे मन्त्रमुच्चारयेद्वाचा वाचिकोऽयं जप स्मृत जिह्वामात्रपरिस्पन्दा दीपदुच्चरितो शिवा तोऽपि वा अपरेरश्रुतः किञ्चित् श्रुतो वोपांशुरुच्यते धिया यदक्षरेश्रेण्या वीर्णाद्वरं पदात्पदं शब्दार्थचिन्तनं भूय कथ्यते मानसो जप वाचिकस्त्येक एव स्यादुपाशुं शतमुच्यते शाहस्रं मानसप्रोक्त सगर्भस्तु शताधिक प्राणायामसमायुक्त सगर्भो जप उच्यते आद्यन्तयोरगर्भोऽपि प्राणायाम प्रशस्यते चत्वारिंशत्समावृत्ति प्राणानायम्य संस्मरेत् मन्त्रं मन्त्रार्थविद्विमा शक्तितो जपेत् पच्चकं त्रिकमेकं वा प्राणायाम समाचरेत् अगर्भं वा सगर्भस्तत्र शस्यते सगर्भदीपि साहस्र्यं सत्यानो जप उच्यते येषु पञ्चविधेष्वेक कर्तव्यशक्तितो जप अङ्गुल्या जपसंज्ञान एकमेव मुदाहमतं रेखया ष्ठगुणं विद्यात् पुत्रजी वैर्दशाधिकं शतस्यांच खमणिभिः प्रवालेस्तु सहस्रकं स्फाटिकैर्दशसाहस्रं मौक्तिकैर्लक्षमुच्यते पद्माक्षैर्दशलक्षं तु सौवर्णैकोटिरुच्यते कुशग्रन्थ्या च रुद्राक्षे अनन्तगुणित भवेत् त्रिशदक्षैकृता माला धनदा जपकर्मिणि सप्तवंशितसङ्ख्याते रक्षे पुष्टिप्रदा भवेत् पञ्चविंशतिसङ्ख्याते कृता मुक्तिं प्रयच्छति अक्षयस्तु पञ्चदशभिर अभिचार फलप्रदा अंगुष्ठं मोक्षदं विद्यात् अर्जनी शत्रुनाशिनीं मध्यमां धनदां शान्तिं करोत्येषा ह्यनामिका अष्टोत्तरशतं माला तत्र सायुद्धतो साधुतमोत्तमा शतसङ्ख्योत्तमा माला पञ्चाशद्विस्तु मध्यमा चतुपञ्चाशदक्षेस्तु यश्रेष्ठा हि प्रकीर्तिता इत्येवं मालया कुर्यात् जपं कस्मै न दर्शयेत् कनिष्ठाक्षरणी प्रोक्ता जपकर्मणि शोभना अङ्गुष्ठेन जपेञ्जप्यं मन्यैर्गुलिभिः सह अङ्गुष्ठेन विना जप्यं कृतं तदफलं यत् गृहे जपं समं विद्यात् त्रोष्टे शतगुणं विदुः पुण्यारण्ये तथा रामे सहस्रगुणमुच्यते अयुक्तं पर्वते पुण्ये नद्यां लक्ष्यमुदाहतं कोटिदेवालये प्राहर अन्तं मम सन्निधौ सूर्यस्याग्नेर्गुरोरिन्दोर्दीपस्य च जलस्य च विप्राणां च गवां चैव सन्निधोषस्य ते जप तत्पूर्वाभिमुखं वश्यं दक्षिणं चाभिचारिकं पश्चिमं धनदं विद्यार्दोत्तरं शान्तिदं भवेत् सूर्याग्नविप्रदेवानां
गुरूणामपि सन्निधो अन्येषां च प्रसक्तानां मन्त्रं न विमुखो जपेत् उष्णिषि कञ्चुकी नम्रो मुक्तकेशो गलावृत अपवित्रकरो शुद्धो विलपन्न जपेत् काचित् क्रोधं मदं श्रुतं त्रीणि निष्ठिवन विभृभ्यणे दर्शनं च स्वनिचानां वर्णयेज्जपकर्मणि आचामेत्स भवेतेषां स्मरेदामां त्वया सदा ज्योतिषीं च प्रपश्येद्वा कुर्याद्वा प्राणसंयमम् अनासनशयानो वा गच्छन्तु स्थित एव वा रथ्यायाम शिवे स्थाने न जपेतिभिरान्तरे प्रसार्य न जपेन् पादो कुङ्कुटासन एव वा यानशय्यादिरूढो वा चिन्ताव्याकुलिचोऽथवा शक्तश्वेत् सर्वमेवैतदशक्तशक्तितो जपेत् किमत्र बहुनोक्तेन समासेन वच शृणु सदाचारो जपशुद्धं ध्यायन् भद्रं समश्नुते आचारः परमो धर्म आचारः परमं धनम् आचारः परमा विद्या आचारः परमा गति आचारहीनपुरुषो लोके भवति नन्दित परत्र च सुखी न स्यात् तस्मादाचारवान् भवेत् यस्य यद्विहितं कर्म वेदे शास्त्रे च वैदिके तस्य तेन समाचार सदाचारो न चेतर सद्विराचरितत्वाच्च सदाचार च उच्यते सदाचारस्य तस्याहुरास्तिक्यं मूलकारणम् आस्तिकश्चेत् प्रमादाद्ये सदाचारदविच्युत न दुष्यति नरो नित्यं तस्मादास्तिकतां व्रजेत् यथेहास्ति सुखं दुःखं सुकृतेर्दुष्कृतेरपि तथा परत्र चास्तीति मतिरास्तिक्यमुच्यते रहस्यमन्यद्वक्ष्यामि गोपनीयमिदं प्रिये न वाच्यं यस्य कस्यापि नास्तिकस्याथवा पशो सदाचारविहीनस्य पतितस्यान्त्यजस्य च पञ्चाक्षरात् परं नास्ति परित्राणं कलौ युगे गच्छतस्तिष्ठतो वापि स्वेच्छया कर्म कुर्वत अशुचेवा शुचिर्वापि मन्त्रोऽयं न च निष्फल अनाचारवतां पुंसां विशुद्धषड्त्वनाम् अनादिष्टोऽपि गुरुणा मन्त्रोऽयं न च निष्फल अन्त्यजस्यापि मूढस्य पतितस्य च निर्मर्यादस्य नीचस्य मन्त्रायं न च निष्फल सर्वावस्थां गतस्यापि मयि भक्तिमतः परं सिद्धयत्येव न सन्देहो नापरस्य तु कास्यचित् न लङ्घतीति नक्षत्रवार योगादयप्रिये अस्यात्यन्तमवेक्ष्याः स्युर्नेश सुप्तः सदोदित न कदाचिन्न कस्यापि रिपुरेश महामनु सुसिद्धो वापि सिद्धो वा सद्यो वापि भविष्यति सिद्ध्वेन गुरुणादिष्ठ सुसिद्ध्व इति कथ्यते असद्वेनापि वा दत्त सिद्धसाध्यस्तु केवल असाधितः साधितो वा सिद्ध्यत्येव न संशय श्रद्धातिशयुक्तस्य मयि मन्त्रे तथा गुरु तस्मान्मन्त्रान्तरास्त्यक्त्वा सापायानधिकारत आश्रयेत् परमां विद्या साक्षात्तञ्चाक्षरीं बुध
મંત્રાંતરેષુ સિદ્ધેષુ મંત્ર એષ ન સિદ્ધયતિ. સિદ્ધે ત્વસ્મિન મહાન મંત્રે તે ચ સિદ્ધ્વા ભવન્ત્યુત. યથા દેવેષ્વ લબ્ધ્યોऽસ્મિ લબ્ધેષ્વપી મહેશ્વરી. મયિ લબ્ધે તુ તે લબ્ધ્વા મંત્રેષ્વેષુ સમો વિધિ. યે દોષા સર્વમંત્રાણાં ન તેસ્મિન્ન સંભવન્ત્યપિ. અસ્ય મંત્રસ્ય જાત્યાદીનપેક્ષ્ય પ્રવર્તનાત. તથાપિ નૈવ શૂદ્રેષુ ફલેષુ પ્રતિયોગીષુ સહસા વિનિયુજ્યિત. તસ્માદેષ મહાબલ. ઉપમન્યુ ઉવાચ એવં સાક્ષાન્ મહાદેવ્યે મહાદેવેન શૂલિના હિતાય જગતા મુક્તઃ પંચાક્ષર વિધિર્યથા. ય ઇદં કીર્તયેદ્વક્ત્યા શૃણુ યાત્વા સમાહિત. સર્વપાપ વિનિમુક્તઃ પ્રયાતિ પરમાં ગતિમ. ઇતિ શ્રી શિવ મહાપુરાણે સપ્તમ્યાં વાયવીય સંહિતાયાં ઉત્તરભાગે પંચાક્ષર મહિમ વર્ણનમ નામ ચતુર્દશોऽધ્યાયઃ. જય ગુરુજી.